सती पंचकं सतीनां सतीं शम्भुमान्यां भवानीं महाशक्तिपीठे विभिन्नाङ्गभूत्या लसन्तीं सुखज्ञानवैराग्यभक्तिर्प्रभादां शुभामादिशक्तिं भजामि। पुरा दक्षयज्ञस्य नाशाय कार्यां निमित्तां तथा कारणां दक्षपुत्रीं शिवस्नेहधाराज्वलन्तीं शिवाङ्गीं नताभीष्टदामीशपत्नीं भजामि। कुकर्म प्रलिप्त प्रकामि प्रमत्त प्रचण्डान्धकारा वरुद्धस्य जन्तोः पुरो स्नेह वात्सल्यधारा प्रदात्रीं शिवां मातरं भक्तिवन्दां भजामि। न भूते भविष्ये तथा वर्तमाने न लोके विलोके तथा यन्त्रदेवी कृपापूर्णदृष्टिस्तवाक्षस्य साम्या जगन्मातरं दातृदेवीं भजामि। शिवामन्दिरं पुत्रगेहं तु मन्ये नितान्तं शिवे तस्य गेहस्य द्वारे निवासं प्रयच्छ प्रभापूर्णबिम्बे सतीं शक्तिपीठस्फुरन्ती भजामि। इति सती पंचकं सम्पूर्णम्।